अलङ्कुर्वन्तु इति। सह निर्देशकाः चन्द्रकान्तवर्याः अपि प्रार्थ्यन्ते मञ्चम् अलङ्कुर्वन्तु इति। विवेकानन्दजयन्ती महोत्सवः। अत्र एतदुत्सवे कार्यक्रमस्य अस्य आध्यक्षं वहन्तु इति परिसरनिदेशकान् सम्प्रार्थये। निदेशकानाम् अनुमत्य अयं कार्यक्रमः अग्रे सरति। उत्तिष्ठत जाग्रत प्राप्यवरान् निबोधत इति घोषवाक्यपुरस्सरं जनानां मनसि जागृतिं सम्पादितवन्तः स्वामी विवेकानन्दवर्याः। चक्षुः निमील्य अन्तरङ्गे देवस्य दर्शनापेक्षया चक्षुरुन्मील्य दरिद्रेषु आर्तेषु दीनेषु देवः अस्माभिः द्रष्टव्यः। तेषाम् उद्धारः एव लोकस्य उद्धारः इति मत्वा स्वीयजीवनं राष्ट्रोद्धाराय समर्पितवन्तः स्वामी विवेकानन्दवर्याः। तेषां संस्मरणम् अस्माभिः अवश्यं कर्तव्यं। तादृश महात्मनां स्मरणेन अस्मासु अपि जागृतिः सञ्जायते। तदर्थं वयमत्र सम्मिलिताः। कार्यक्रमस्यास्य निर्विघ्नपरिसमाप्त्यर्थं मङ्गलाचरणं कुर्वन्ति अस्माकं परिसरीय छात्रा पूजना शास्त्री तृतीयवर्षीया। तामत्र आह्वयामि। नमोस्तुते नमोस्तुते सत्यस्वरूपिणी अम्बा सत्यस्वरूपिणी अम्बा सत्यस्वरूपिणी अम्बा नित्यानन्दिनी विष्णुविलासिनी नित्यानन्दिनी विष्णुविलासिनी ज्योतिर्मयी नमोस्तुते परञ्ज्योतिस्वरूपिणी श्रीदेवी ज्योतिर्मयी नमोस्तुते नमोस्तुते धरणिदीनजनस्तुते ज्योतिं धरणिदीनजनस्तुते ज्योतिं करुणानुग्रहप्रदे ज्योतिं धरणिदीनजनस्तुते ज्योतिं करुणानुग्रहप्रदे ज्योतिं वरपदयुगलं नमामि ज्योतिं वरपदयुगलं नमामि ज्योतिं नमामि ज्योतिं ज्योतिं वरपदयुगलं नमामि ज्योतिं हरिहर गुरुदास नुते ज्योतिं वरपदयुगलं नमामि ज्योतिं
नुते ज्योतिं ज्योतिर्मयी नमोऽस्तु ते परञ्ज्योतिस्वरूपिणी श्रीदेवी ज्योतिर्मयी नमोऽस्तु ते नमोऽस्तु ते नमोऽस्तु ते नमोऽस्तु ते। आयुष्मत्यै पूजनायै साधुवादाः। इदानीम् अस्माकम् आचारानुसारेण कुलगीतम् अत्र स्थाप्यते। सर्वे उत्थाय गौरवं प्रदर्शयामः। श्रुतवतां सर्वेषां धन्यवादाः। तीर्थहल्लिनगरे विद्यमान अनन्तमूर्ति सर्वकारीय प्रौढशालायां संस्कृतशिक्षकत्वेन कार्यं कुर्वाणाः विद्वांसः एच्.एम्. सुधीरवर्याः अस्मान् उद्बोधयितुम् अत्र सम्प्राप्ताः वर्तन्ते। अस्माकं सौभाग्यवशात् तेषां परिचयपुरस्सरं तेषां स्वागतम् अन्येभ्यः सर्वेषामपि स्वागतं व्याहर्तुं समितिसमन्वयकान् वैद्यवर्यान् अत्र आकारयामि। नमो विद्यागणपतये नमः शङ्करशारदाभ्यां नमः सभायै। एतद्दिनं महत्त्वपूर्णदिनं भवति। अद्य
कार्यक्रमत्रयम् अस्माभिः अनुष्ठीयते। तस्य समापनोत्सवकार्यक्रमः अद्य भविष्यति। विवेकानन्दजयन्त्युत्सवः इति नाम्ना अस्माभिः छात्राणां कृते स्पर्धा आयोजिता आसीत्। एवमेव अद्य समापनकार्यक्रमः भविष्यति। पुनश्च अस्मिन्नेव कार्यक्रमे युवनिधि सम्पोषणदृष्ट्या अत्र युवनिधिसङ्ग्रहोऽपि अस्माभिः करिष्यते। एतत् कार्यं कर्तव्यम् इति अस्माकं विश्वविद्यालयस्य निर्देशः वर्तते। अतः सर्वादौ अहम् एतादृशस्य विशिष्टस्य कार्यक्रमस्य आयोजनार्थम् अस्माकं कृते मार्गदर्शकाः भवन्ति अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिवर्याः आचार्याः श्रीनिवासवरखेडिवर्याः तेभ्यः नमो वाकं स्वागतं व्याहरामि। अस्मिन्नेव क्रमे अस्माकं विश्वविद्यालयस्य कुलसचिवाः वर्तन्ते आचार्याः गायत्री मुरलीकृष्णवर्याः तेभ्योऽपि अहं हृदयेन स्वागतं व्याहरिष्यामि। अस्मिन् कार्यक्रमे के अतिथिरूपेण आह्वातव्याः इति चिन्तनं कृतं। तदानीं यदा पत्रं मुख्यालयात् प्राप्तम् अस्माकं सहनिदेशकवर्याः आचार्याः चन्द्रकान्तवर्याः उक्तवन्तः आचार्याः यदा आयान्ति तदा एतस्मिन् विषये चिन्तयामः, किन्तु विद्वांसः अपि सन्ति, युवानः अपि सन्ति, एवं संस्कृतक्षेत्रे सेवां कुर्वाणाः वर्तन्ते सुधीरवर्याः अत्रैव अनतिदूरे विद्यन्ते, तान् आह्वयामः इति उक्तवन्तः आसन्। एवं यदा निदेशकाः सम्प्राप्ताः ततः परं चिन्तनम् अस्माभिः कृतं। आचार्याः हंसधर झामहोदयाः अपि अङ्गीकृतवन्तः। अस्माभिः सम्पर्कः विहितः। विद्वांसः सुधीरवर्याः अस्माकं प्रार्थनाम् अङ्गीकृतवन्तः। अहं तु यदा शिक्षणाभ्यासार्थं तत्र गतवान् तदानीं सामान्यतया परिचयम् एव प्राप्तवान्। तेषां विषये अध्ययनवेलायामपि किञ्चिदहं श्रुतवान् आसम्, किन्तु तेषां विवरणम् अद्य प्राप्य दृष्टवान्। अत्र अनेके अंशाः मया ज्ञाताः। अत्रैव शृङ्गेर्याः समीपे कावडी हेग्गद्दे इति अस्ति, तत्रत्याः इमे वर्तन्ते। एवमेव अध्ययनम् अपि अत्रैव समीपे कृतवन्तः। JCBM महाविद्यालये प्रौढशिक्षणं पदवीपूर्वशिक्षणं च एते प्राप्तवन्तः। ततः परं मैसूरुनगरस्थ श्रीमन्महाराजसंस्कृतमहापाठशालायां व्याकरणशास्त्रे विद्वत्पदवीं प्राप्तवन्तः। ततः परं तिरुपतिराष्ट्रीयसंस्कृतविद्यापीठे B.Ed एवं M.Ed इति अध्ययनं कृतवन्तः। ततः परं कर्नाटकराज्ये संस्कृतशिक्षकपदम् इति सूचना आगता प्रसारिता। एकमेव पदम् अस्माकं राज्ये आसीत्। तदा इमे तत्पदं प्राप्तवन्तः। प्राप्य एते हासनक्षेत्रे अरकलगोडु नगरे सर्कारी महाविद्यालयः वर्तते, तत्र प्रौढशाला विभागे सर्वादौ नियुक्ताः। सप्तोत्तर-2000 अद्य पर्यन्तं मैसूरुनगरस्थ अष्टाङ्गयोगवेदान्तकेन्द्रे ये पाश्चात्याः भवन्ति तेषां कृते योगतत्त्वशास्त्रस्य, संस्कृतस्य, भगवद्गीतायाः एवं धर्मग्रन्थानां बोधनमिमे कुर्वाणाः वर्तन्ते। एवमेव 15-2000 न्यूयार्क् नगरस्थ अष्टाङ्गयोग लाङ्ग् ऐल्याण्ड् इति योगकेन्द्रं वर्तते। तत्र अन्तर्जालमाध्यमेन योगशास्त्रस्य पाठनम् इमे कुर्वाणाः वर्तन्ते। एवमेव
नित्यं एते सुधर्मा इति प्रसिद्धा दिनपत्रिका भवति। एषा पत्रिका विश्वे एव प्रथमा संस्कृतभाषायाः दिनपत्रिका वर्तते। अस्यां पत्रिकायां वार्तायाः लेखनम् इमे सर्वदा करिष्यन्ति। एवमेव रक्तराङ्कवा इति संस्कृत पत्तेदारी कथा इति कन्नडभाषया वयं वदामः। तादृशकादम्बरीम् एते लिखितवन्तः। 14-2000 वर्षे कर्नाटकसंस्कृतविश्वविद्यालयेन हिरियण्ण ग्रन्थपुरस्कारं एते प्राप्तवन्तः। एतादृशाः अत्रैव अनतिदूरे तीर्थहल्ली इति अस्ति, तत्र डाक्टर् UR अनन्तमूर्ति महाविद्यालये प्रौढशाला विभागे सम्प्रति संस्कृतशिक्षकाः वर्तन्ते। तादृशाः अद्य अत्र प्राप्ताः इति अस्माकं प्रमोदस्य विषयः। तेषां स्वागतं पुष्पगुच्छप्रदानेन कुर्वन्तु इति आचार्यान् हंसधर झा महोदयान् अस्माकं परिसरस्य निदेशकान् सम्प्रार्थये। अस्माकं परिसरस्य निदेशकाः भवन्ति हंसधर झा महोदयाः। तेषां पुरतः अहं बकः। बकानां समूहे हंसः एव शोभते। तेषां स्वागतम् अतः पुष्पगुच्छप्रदानेन आचार्यान् चन्द्रकान्तवर्यान् सहनिदेशकान् प्रार्थये पुष्पगुच्छप्रदानेन स्वागतं कुर्वन्तु इति। अस्माकं परिसरे सहनिदेशकरूपेण कार्यं कुर्वन्ति सर्वेषाम् अपि प्रियाः आचार्याः चन्द्रकान्तवर्याः। तेषां स्वागतं पुष्पगुच्छप्रदानेन कुर्वन्तु इति आचार्यान् रामचन्द्रल बालाजीवर्यान् निवेदये। एवमेव अत्र समुपस्थिताः वर्तन्ते अस्माकं परिसरस्य विभिन्नविभागीयाः आचार्याः। तेभ्यः सर्वेभ्योऽपि अहं हृदयेन स्वागतं वितरामि। अस्मिन् कार्यक्रमे समुपस्थिताः वर्तन्ते अस्माकं परिसरस्य सर्वेपि छात्राः। तेभ्योऽपि अहं स्वागतं व्याहरामि। एवमेव विशिष्टतया अत्र सर्वदा कार्यक्रमे कार्यं कुर्वन्ति अस्माकं वाग्वर्धिनी परिषदः कार्यदर्शिनः अन्ये सदस्याः। तेभ्योऽपि अहं स्वागतं व्याहरामि। संयोजकेभ्यः अपि अहं स्वागतं व्याहृत्य श्यामसुन्दरवर्येभ्योऽपि अहं स्वागतं व्याहृत्य स्वागतात् विरमामि। स्वागतिकाः नारायणवैद्यवर्याः शिक्षाशास्त्रविभागप्राध्यापकाः तेभ्यः अपि पुष्पगुच्छप्रदानेन स्वागतं व्याहरामि। स्वामी विवेकानंद जयंत्युत्सवम् उपलक्ष्य अस्माकं परिसरे स्पर्धाः सञ्चालिताः आसन्। तत्र पुरस्कारवितरणं कुर्वन्तु इति अभ्यागतवर्यान् सम्प्रार्थये। कार्यक्रमम् अस्माकं मित्रवर्याः HD रामचन्द्रवर्याः कुर्वन्ति। श्री गुरुभ्यो नमः। विवेकानंद जयंत्युत्सव उपलक्ष्य में हम एक भाषण रखे हुए थे। सभी बच्चे ने लगभग 12 बच्चे ने पार्टिसिपेट किया था। संस्कृत में, इंग्लिश में, कन्नड़ में,
सभी भाषण ने दिया, उनमें से क्षम्यताम् इदानीं प्रास्ताविकभाषणम् अस्माकं सह निदेशकाः चन्द्रकान्तवर्याः कुर्वन्ति, तान् अत्र आह्वयामि। क्षम्यताम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। भारतीकरुणापात्रं भारतीपदभूषणं भारतीपदमारूढं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखरभारतीम्। अविद्यामूलनाशिन्यै विद्यावयवमूर्तये सर्वविद्याप्रदायिन्यै मूकाम्बायै नमो नमः। मान्याः परिसरस्य निदेशकवर्याः तथैव अभ्यागताः मान्याः HM सुधीर्वर्याः एवमेव नारायणवैद्यवर्याः ज्येष्ठाः प्राध्यापकाः कनिष्ठाश्च प्राध्यापकाः प्रेयांसः छात्राः, अत्र प्रास्ताविकं किञ्चित् वक्तव्यमिति अस्माकं नारायणवैद्यवर्यैः उपकल्पितं। यतोहि अहम् अत्र उपविशामि इत्यतः कारणात् स्यात्। अस्तु, अत्र कार्यक्रमोऽयम् अत्यन्तप्रासङ्गिकः अस्ति। अस्माकं कुलपतीनां कल्पनाचिन्तनं च विशिष्टरूपेण सर्वदा भवति। यतोहि चिन्तयन्तु भवन्तः, स्वामी विवेकानन्दवर्याः 63 शतके वर्षे जनवरी 12 दिनाङ्के जन्म अवाप्नुवन्, अथवा किञ्चित् दिव्यं तेजः भूमिं प्रति समागतं तस्मिन् दिने। अनन्तरकाले ते परमहंसानां श्रीरामकृष्ण आचार्याणां सविधे सन्यासदीक्षादिकं प्राप्य आध्यात्म अध्ययननिरताः चिन्तनपराः। अनन्तरं ते पाश्चात्यप्रपञ्चे अस्माकं भारतदेशस्य लाञ्छनम् अथवा सनातनधर्मं प्रसारितवन्तः। तत्र पाश्चात्यदेशे सर्वत्र सनातनधर्मस्य, भारतदेशस्य संस्कृतेः प्रचारं प्रसारं कुर्वन्तः ते श्रीलङ्कादेशं प्रति समागताः। तत्र समागत्य तत्र विविधस्थानेषु धर्मजागरणं कृत्वा सप्तनवत्युत्तर 18 शतके वर्षे ते भारतं प्रति आगन्तुं जनवरी 23 दिनाङ्के आगन्तुं सिद्धाः आसन्। लास्ट् कैंडी मध्ये अहम् इति चिन्तयामि, कैंडी एंड सिलोन मध्ये ते भाषणं कृत्वा ततः निर्गताः। 26 जनवरी रामनाडु इत्यत्र प्राप्तवन्तः। पश्यन्तु, वैशिष्ट्यं पश्यन्तु, तद्दिने एव यदा ते भारतं प्रति आगतवन्तः 23 जनवरी, तद्दिने भुवमवतीर्णाः अस्माकं सुभाषचन्द्र बोस् वर्याः। अद्य पराक्रमदिवसः अस्ति।
अस्माकं देशे पराक्रमदिवसः, स्वातन्त्र्ययोद्धृषु अग्रगण्याः सुभाषचन्द्रबोस्वर्याः तद्दिने एव 1897 जनवरी 23 तद्दिने एव नरेन्द्ररूपेण जन्म प्राप्य स्वामी विवेकानन्दाः जाताः। ते भारतं प्रति पुनरागताः। तद्दिने अत्र सुभाषचन्द्रबोस्वर्याणाम् अवतरणं जातम्। अतः एतत् सर्वम् अपि संयोज्य सप्ताहात्मकः युवदिनोत्सवः आचरणीयः इति अस्माकं कुलपतीनां विशिष्टकल्पना अस्ति। तदनुगुणम् अद्य युवदिनोत्सवः पराक्रमदिवसे आचर्यमाणः अस्ति। अतः एतद्दिनम् एतादृश उत्सवार्थम् अत्यन्तप्रासङ्गिकम् अस्ति इति निरूपयितुम् अहं प्रयत्नम् अकार्षम्। यदा 26 तमे दिनाङ्के जनवरी 26 1897 तमे दिनाङ्के ते कल्कत्ताम् आगतवन्तः। तदा कल्कत्ता पश्चिमबङ्गराज्यस्य कल्कत्ता नगरे युवकान् उद्दिश्य स्वामी विवेकानन्दवर्याः उद्बोधनं कृतवन्तः। तत्र ते युवकान् उद्दिश्य उक्तवन्तः, उत्तिष्ठत जाग्रत प्राप्यवरान्नि बोधत। यदि युवकाः जागरूकाः भविष्यन्ति तर्हि अवश्यमेव देशः, अस्माकं धर्मः रक्षितः भवति, स्वस्थः भवति, नो चेत् न भवति। तदर्थमेव तेषां मुखात् निर्गतम् इदं वाक्यं, प्रथम उद्बोधने एव निर्गतं वाक्यमस्ति, उत्तिष्ठत जागृत प्राप्यवरान्नि बोधत। एतद् वाक्यमपि वेदमूलकतया एव निर्गतम् अस्ति। युवात् स्यात् साध्युवात् ध्यायकः, युवा स्यात् युवात् ध्यायकः, आशिष्टो दृढिष्टो बलिष्ठः। युवा दृढिष्ठः स्यात्, बलिष्ठः स्यात्, ध्यायकः स्यात्, अध्यायकः इत्युक्ते अध्ययनरतः स्यात्। तादृशरूपेण उद्बोधनं कृतवन्तः। यतोहि सनातनधर्मस्य ह्रासः बहु आसीत्। वयं पाश्चात्यानाम् अधीने जीवमानाः इत्येव वक्तव्यं, जीवन्तः न जीवमानाः इत्येव वक्तव्यं। यतोहि तादृश शीलम् अस्माकं जातमासीत्, स्वभावः एव जातः आसीत्। भारतीयाः तथा भवन्ति स्म। तदा ते जागरणं कृतवन्तः, युवकानां जागरणं सम्पादितवन्तः। तथैव 26 जनवरी 1897 तमे दिने ते यदा उद्बोधितवन्तः तदा तेषां मुखादेकं वाक्यम् आगतमस्ति, टु गिव् इण्डिया, टु लिव् इण्डिया, टु डै अथवा फार् डै इण्डिया, इट् विल् बिकम् ए कीनोट् फार् फर्दर् 50 इयर्स् इति। अग्रिम 50 वर्षाणां कृते एतद् वाक्यं कुञ्चिका वाक्यं भविष्यति, कीलकं वाक्यं भविष्यति, मूलं वाक्यं भविष्यति। करेक्ट् 50 इयर्स् 1947 तमे वर्षे अस्माकं स्वातन्त्र्यम् आगतम्। इत्युक्ते ते भविष्यरूपेण तद्दिने एव उक्तवन्तः। 50 वर्षेषु अस्माकं देशस्य स्वातन्त्र्यम् आगच्छति, तदा सर्वेपि युवानः जागरूकाः भविष्यन्ति इति। अतः सर्वदा ते युवकानां प्रेरकाः, भारतीयानां प्रेरकाः, तथैव सर्वेषाम् अपि अस्माकं भारतदेशीयानां, भारतवासिनां प्रेरणाशक्तिरूपेण स्वामी विवेकानन्दवर्याः वर्तन्ते। अतः
अस्मिन् दिने तेषां जन्मदिनं नास्ति चेदपि पराक्रमदिने युवदिनम् इति आचरणं क्रियमाणम् अस्ति। अतः अस्मिन् सन्दर्भे वयं सर्वेपि अनिवार्येण जागरूकाः भविष्यामः, यतोहि इदानीमपि सः कालः आगतः, पुनः अस्माकं सनातनधर्मस्य अस्माकं देशस्य उपरि कुतन्त्रं चलति, पराक्रमणं चलति, अन्येषाम् आक्रमणम्। अतः एतत् सर्वं नियन्त्रणीयं चेत् अस्माभिः भारतीयैः विशेषेण युवकैः जागरूकैर्भाव्यमेव, तत्र संशयः नास्ति। अतः आदिरन्तेन सहेता इति जनवरी 12 दिनाङ्कतः 23 दिनाङ्कं यावत् अस्माकं युवदिनोत्सवः आचरितः अस्ति। अस्मिन् कार्यक्रमे बह्व्यः स्पर्धाः अपि सञ्चालिताः। तद्दिशि अग्रे कार्यक्रमः पुरस्कारवितरणादिकार्यक्रमाः भविष्यन्ति। अतः सन्दर्भेऽस्मिन् प्रास्ताविकरूपेण किञ्चिदेव उक्त्वा विरमामि। धन्यवादः। एतादृश अवसरं कल्पितवद्भ्यः नारायणवैद्यवर्येभ्यः विशेषतः कार्तज्ञं विनिवेद्य विरमामि। धन्यवादः। आचार्येभ्यः चन्द्रकान्तवर्येभ्यः सान्दर्भिकं धन्यवादं समर्पयामि। विवेकानन्दजयन्तीम् उपलक्ष्य भाषणस्पर्धा आयोजिता आसीत्। तत्र अस्माकं परिसरीयाः बहवः छात्राः भागं गृहीतवन्तः। सर्वेपि पुरस्कारार्हाः वर्तन्ते, परन्तु तत्र त्रयाणामेव चयनम् इति स्वीकृत्य चयनं कृतमस्ति। तत् कार्यक्रमं निर्वहन्ति अस्माकं सुहृदः रामचन्द्रवर्याः। तान् अत्र आह्वयामि। श्री गुरुभ्यो नमः। जैसे श्याम सुंदर जी ने बताया वैसे ही विवेकानंद जयंती उपलक्ष्य में हम भाषण स्पर्धा और क्विज भी, ऑनलाइन क्विज भी बहुत सारे बच्चे ने किए हैं, तो वैसे ही ई सर्टिफिकेट भी प्राप्त किए हैं। वैसे ही भाषण स्पर्धा भी हमने कल करवाए थे। उसमें से सांत्वन पुरस्कार ले रही है गगना HV, शिक्षा शास्त्री 2nd ईयर। ये पुरस्कार ने जो अभ्यागत आए हैं उन्होंने दे रहे हैं। उनसे निवेदन करता हूँ तो छात्रों को उत्साह बढ़ाए। तृतीय स्थान रोहित शर्मा, शिक्षा शास्त्री 2य वर्ष। वैसे ही 2य स्थान वैष्णवी हेद्दूर शेट्टी। और प्रथम स्थान पौर्णमी KP। वैसे ही बहु क्विज में भी भाग लिए अपने बच्चों ने, वैसे ही ई सर्टिफिकेट भी प्राप्त किए हैं। तो इसके सभी विवेका जयंती उपलक्ष्य में ही था। धन्यवाद। धन्यवाद महोदय। अभ्यागतवर्येभ्यः धन्यवादाः। रामचन्द्रवर्येभ्यः अपि धन्यवादाः। यूनां कल्याणाय निधिसङ्ग्रहः कर्तव्यः इति आदिष्टाः। तदर्थमेव अत्र अस्माकं विश्वविद्यालयपक्षतः अभिनवप्रकल्पः आयोजितः। अत्र युवनिधिकोशः इति कश्चन कोशः संस्थापितः। सर्वे वयमत्र निधिसमर्पणं कुर्मः। एवम् अत्र यदि स्थापनार्थं नास्ति चेत् अनन्तरं QR कोड् मध्ये स्केन् कृत्वापि प्रेषयितुं शक्नुवन्ति। तस्य रेसिप्ट् अस्माकं कृते प्रेषणीयं, वैद्यवर्याणां कृते प्रेषणीयं। ते तत्र मुख्यालयं प्रति प्रेषयन्ति। इदानीं युवनिधिसङ्ग्रहः।
छात्राः अध्यापकाः सर्व पूर्वम् अस्माभिः सूचितं कक्षाप्रतिनिधयः सङ्ग्रहणं कृत्वा समर्पयन्ति चेत् उत्तमं भवति इति। यदि कक्षाप्रतिनिधयः सङ्ग्रहणं कृतवन्तः तर्हि कक्षा प्रतिनिधयः आगत्य अत्र समर्पयन्तु। यदि तथा न सङ्ग्रहीतं यथेच्छम् अत्र आगत्य यथाशक्ति धनसमर्पणं कर्तुं प्रभवन्ति। न तत्रैव अस्ति, पुरतः एव QR कोड् स्थापितम् अस्माभिः। हा, अपेक्षते। तत् स्क्रीन्शाट् स्वीकृत्य वैद्यवर्याणां कृते प्रेषयन्तु, यैः सद्यस्कमाध्यमेन अत्र धनं प्रेषितं QR कोड् कृते मध्ये स्केन् कृत्वा। सर्वेभ्यः धन्यवादाः। सम्प्रार्थये अभ्यागतवर्यान् स्वीय उद्बोधकवचनैः अस्मान् उद्बोधयन्तु इति। भवताम् इच्छानुसारेण 10 रूप्यकं वा 20 रूप्यकं वा अतः यथेच्छम् अत्र स्थापयितुं शक्नुवन्ति, अत्र सङ्कोचः मास्तु इति। अभ्यागतवर्यान् सम्प्रार्थये अस्मान् उद्बोधयन्तु इति। श्री गणेश शारदा गुरुभ्यो नमः। आराध्यदेवस्य अनन्तपद्मनाभस्वामिनः पादारविन्दयोः भक्तिपूर्वकं प्रणामान् समर्पयामि। जगद्गुरूणां चरणारविन्देषु भक्तिपूर्वकं प्रणामं समर्प्य, तथैव ये च विद्वांसः वेदिकायां सन्ति तेभ्यः सर्वेभ्यः मदीयानि नमांसि। अत्र आगत्य भाषणं कर्तुम् अहं समर्थो वा इति न जाने अहं वस्तुतः। यतः अस्यां वेदिकायां प्रायशः प्राध्यापकाः, कुलपतयः, बहवः विद्वांसः उन्नतपदे स्थिताः एव प्रायशः अभाषन्त इति मन्ये। यदा नारायणवैद्यमहाभागाः मां दूरवाण्या असूचयन् एवमस्ति कश्चन कार्यक्रमः अभ्यागतरूपेण भवता आगन्तव्यमिति, तदा अहम् अचिन्तयम् किमत्र अहमपि आगत्य भाषितुं शक्नोमि वा। यतः यत्र संस्कृतमेव सर्वदा जीवति तत्र भाषणमित्युक्ते सामान्यं न। अन्यत्र सर्वत्र भाषणं कर्तुं शक्नुमः,
तर्हि किमर्थम् अहम् अङ्ग्यकरवम् इत्युक्ते तत्र चापलद्वयं भवन्तः जानन्ति एव चापलाय प्रचोदितः इति उच्यते तद्वदेव चापलद्वयेन अहं प्रचोदितः अभवम्। तर्हि चापलद्वयं किं? संस्कृतभाषणस्य चापल्यं तद् प्रथमं मम, यतः अत्र मम गुरवः आसन् गिरिधरशास्त्रीमहाभागाः पदवीपूर्वकक्षायां। भवन्तः जानन्ति एव 12 तेषां नैपुण्यं वर्तते, निरर्गलं भाषन्ते ते। तान् दृष्ट्वा एव अहं स्फूर्तिम् अविन्दं, तदा एव निश्चयः मया अकारि एवमेव मया भाषणं करणीयमिति। तदनन्तरं यदा अहं मैसूरुनगरम् अगच्छं तदा HV नागराजराव महाभागाः, भवन्तः जानन्ति एव अहमेव एकदा वेदिकायाम् उक्तवान् भवन्तः भाषणचुञ्चवः इति। यतः तेषां वैशिष्ट्यं कथम् इत्युक्ते यथा श्रोतारः वाञ्छन्ति तथा ते भाषन्ते। यदि कृदन्तानि एव प्रयोक्तव्यानि तर्हि कृदन्तानि एव प्रयुज्यन्ते, यदि दातवः तर्हि दातवः एव, यदि एङ्ग्लुगन्तशब्दाः तर्हि एङ्ग्लुगन्तशब्देषु एव तेषां भाषणं भवति। तादृशी निपुणता प्रायशः अन्येषां न भवितुमर्हति। भवन्तः अत्र पश्यन्ति, यथा पूर्वमेव मया भणितं, केवलं संस्कृतज्ञाः एव अत्र राजन्ते इति। एवं प्रकारेण भाषणस्य आसक्तिः समजनि। किन्तु यदा अहम् अध्यापकरूपेण नियुक्तः संस्कृतभाषणस्य कदापि अवकाशः न भवति। तत्र उपन्यासार्थं गच्छामि, भाषणार्थं गच्छामि, मातृभाषा एव भवति। अतः यदा ते असूचयन् विवेकानन्दविषये मम ज्ञानं किमपि नास्ति, तथापि अहम् अङ्गीकृतवान्। द्वितीयं चापल्यं किम् इत्युक्ते विवेकानन्दविषये अध्ययनस्य चापल्यं। भाषणव्याजेन किञ्चित् अध्येतुं शक्यते इति चिन्तितवान्। अत एव मम गुरवः गङ्गाधरभट्टमहाभागाः सर्वदा कथयन्ति स्म, भाषणं यदि भवति चेत् सर्वदा अङ्गीकरोतु, अन्यथा न पठन्ति। यतः भाषणमस्ति चेत् किञ्चित् वक्तव्यं चेत् अध्ययनं करणीयमेव इति धिया अहम् अङ्गीकृतवान्, अस्तु अहम् आगमिष्यामि इति। तदनन्तरं विवेकानन्दविषये जन्मदिनोत्सवः, अत्र कार्यक्रमाः स्पर्धाः अपि आयोजिताः। तासु स्पर्धासु ये च विजेतारः सन्ति तेभ्यः अभिनन्दनानि समर्पयामि। तथैव ये च भागम् अहवन् तेभ्यः अपि अभिनन्दनानि, यतः ते अग्रे प्रथमस्थानं वा द्वितीयस्थानं वा लभन्ते इति अहं विश्वसिमि। तर्हि विवेकानन्दजन्मदिनोत्सवः तदपि संस्कृतक्षेत्रे। सर्वदा अहं विचिन्तयामि, संस्कृतभिन्नक्षेत्रेषु अपि संस्कृतज्ञाः विराजन्ते, किन्तु तान् संस्कृतक्षेत्रे केऽपि न स्मरन्ति। उदाहरणार्थं त्यागराज आराधना कुत्र भवति? सङ्गीतक्षेत्रे। किन्तु तेषां संस्कृतज्ञानमासीत्, तदनन्तरं संस्कृतं कथं प्रयोक्तव्यम् इति तेषां ज्ञानमासीत्। अत एव जगदानन्दकारक, जानकी प्राणनायक, संस्कृतस्य गीतं तत् वयं न स्मरामः। एवमेव विवेकानन्दवर्याः, वयं जानीमः अन्तिमदिने किमभूत्। तद्दिने प्रातः 2 वादने शय्यातः उदतिष्ठन्, तदनन्तरं शौचासमनन्तरं संस्कृतव्याकरणं ते अपाठयन्। प्रत्यहं संस्कृतव्याकरणपाठः आसीत् इति अहं श्रुतवान्। तदनन्तरं शुक्लयजुर्वेदपाठनं ते अकुर्वन्, शुक्लयजुर्वेदीयाः, अतः शुक्लयजुर्वेदम् अबोधयन्। तत्पश्चात् सहोद्योगिभिः सह अत्र वेदपाठशालायाः वर्धनं कथं भवेत् इति विचिकित्सा तैः कृता। तत्पश्चात् प्रकोष्ठं गत्वा ध्यानस्थाः, पुनः ते बहिर्नागताः, योगमार्गेण स्वप्राणान् ते अत्यजन्। अतः संस्कृतज्ञैः सर्वदा ते स्मर्तव्याः एव। मरणात् स्मरणम् इत्युच्यते। सामान्याः यदि म्रियन्ते तान् केऽपि न स्मरन्ति, केवलं महान्तः एव ते यदि म्रियन्ते सर्वेपि तान् स्मरन्ति। अतः अत्र स्मरणस्य यः कार्यक्रमः
अत्यन्तं समर्थनीयः इति अहं भावयामि। विवेकानन्दविषये अङ्कांशरूपेण भवन्तः जानन्ति एव। तेषां जन्म कदा अभूत्, किं ते अकुर्वन्, चिकागो मध्ये भाषणं कृतवन्तः, बहून् विषयान् सर्वदा शृण्वन्ति पठन्ति च। किन्तु संस्कृतक्षेत्रे अत्र युवानः सन्ति। पूर्वमेव अहं वैद्यवर्यान् अपृच्छं कया भाषया, संस्कृतभाषया तु अहं भाषे, किन्तु अन्या भाषा इति चेत् हिन्दीभाषया अपि वक्तुं शक्यते, आङ्ग्लभाषया अपि वक्तुं शक्यते इति तैः उक्तं। यतः समस्तभारतदेशात् तत्र छात्राः सन्ति। यदा विवेकानन्दविषये चिन्तनं कुर्मः, तेषां जन्मविषये सर्वेपि जानन्ति। भगवद्गीतायाम् अर्जुनः पृच्छति, योगभ्रष्टानां का गतिः इति। योगभ्रष्टः इत्युक्ते योगमार्गाच्युतः इति अर्थः न। कश्चन योगमार्गे अस्ति, अकस्मात् सः म्रियते, तर्हि तस्य का गतिः। बहवः पृच्छन्ति माम्, अहं योगं करोमि अथवा आध्यात्मिकसाधनां करोमि, यदि आकस्मिकरीत्या अहं म्रिये तर्हि मम का गतिः इति। तदा अहं वदामि, श्रीकृष्णस्य वचनं, न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। यः उत्तमकार्याणि करोति तस्य गतिः सद्गतिरेव। किमर्थम् अत्र तस्य वचनस्य प्रस्तावः इति चेत्, विवेकानन्दानपि तादृशमेव जन्म। प्रायशः पूर्वजन्मनि तेषां योगसिद्धिरासीत्, अतः ते जन्मतः एव तादृशीं मेधाशक्तिम् अलभन्त। अन्यथा कथं भवति तादृशी मेधाशक्तिः? कस्यापि भवितुं नार्हति खलु। तस्यैव जन्मसिद्धिः इत्युच्यते। जन्मौषधिमन्त्रतपःसमाधिजाः सिद्धयः, तदेव योगसूत्रं कथयति खलु, जन्मसिद्धिः। जन्मतः तादृशजनानां पूर्वजन्मनि यैः साधना कृता, साधना अनुवर्तते, कदाचित् ते उत्तमकुटुम्बेषु जन्म प्राप्नुवन्ति, पुनः तादृशमेव परिसरं ते लभन्ते इत्यादि वचनानि भगवता उक्तानि। अधुना अस्मिन् अवसरे 20 निमेषः दत्तः, अन्यथा न चिन्तयन्तु। यतः प्रायशः चिन्तयन्तः भवन्ति सर्वेपि, अयं कियत्पर्यन्तं भाषते इति। पूर्वमेव मया उक्तम्, अहं तादृशान् भाषणचुञ्चून् दृष्ट्वा अहं प्रवृद्धः। भाषितुं यद्यपि शक्तिरस्ति, किन्तु 20 निमेषाः दत्ताः। अत्र किं कर्तुं शक्नुमः इत्युक्ते, विवेकानन्दस्य जीवनं यदि विमृशामः, भगवत्पादशङ्कराचार्याणां जीवनस्य अनुसरणं तत्र दृश्यते। सन्यासिनां कार्यद्वयम्, आत्मोद्धारः लोकोद्धारश्च। केवलं सन्यासिनः आत्मोद्धारमेव वाञ्छन्ति, कुर्वन्ति चेत् लोकस्य का गतिः? अत एव विवेकानन्दः इति पश्यन्तु कथमस्ति नाम। विवेकः सर्वत्रापि अस्ति। योगशास्त्रेपि प्रकृतिपुरुषविवेकः, वेदान्तशास्त्रे नित्यानित्यवस्तुविवेकः, साधनचतुष्टये प्रथमं साधनं। विवेकानन्दवर्याः विवेकं प्राप्नुवन्, विवेके प्राप्ते किं भवति? आनन्दः। आनन्दः आयात्येव, सः नित्यः आनन्दः। अस्माकम् आनन्दस्तु अद्य भवति, श्वः गच्छति, पुनः दुःखम् आयाति। यदा विवेकं ते प्राप्नुवन्, आनन्दञ्च अन्वभवन्, तदा ते चिन्तनं कृतवन्तः, यथा अहम् आनन्दी अस्मि, तथा अन्येपि आनन्दम् अनुभवेयुः। स एव लोकोद्धारः इति। अतः एव सर्वत्र अटनं ते अकुर्वन्। अधुना पश्यन्तु, शङ्कराचार्यवर्यः किम् अकुर्वन्? तदा विदेशकल्पना नासीत्, तथैव समुद्रोल्लङ्घननिषेधोऽपि आसीत्। अतः केवलम् आभारतम् अटित्वा
पाखण्डखण्डनं बौद्धमतनिरासः एतानि कार्याणि ते अकुर्वन् सनातनधर्मस्य प्रतिष्ठापनम् अकुर्वन्। तथैव विवेकानन्दवर्याः अपि आदौ भारते सर्वत्रापि प्रतिष्ठापनं कृत्वा तदनन्तरं केत्रीनरेशस्य साहाय्येन विदेशान्ते अगच्छन्। अत्रापि कारणमस्ति किमर्थम् अहं भाषणम् अङ्गीकृतवान् इत्युक्ते प्रत्यहं विदेशीयान् पाठयामि। अत्र मूलाधारशिला केन स्थापिता? विवेकानन्दवर्यैः एव मूलाधारशिला स्थापिता। ते एव प्रथमवारं विदेशम् अगच्छन्। तदा कथं टीकाप्रहारान् सम्मुखीकृत्य भाषणं कृत्वा तत्रैव वर्षद्वयम् उषित्वा धर्मप्रसारं ते अकुर्वन्। अतः यथा शङ्कराचार्याः धर्मप्रचारम् अकुर्वन् तथैव एतेपि सर्वत्र कृतवन्तः। तदनन्तरं शङ्कराचार्याणां जीवनम् एकवारं पश्यन्तु। तत्र यथा ते विदुषः प्रति ग्रन्थान् अलिखन् तथैव सामान्यजनाः अपि वेदान्तं जानीयुः इति बहूनि स्तोत्राणि ते अरचयन्। वेदान्तस्य स्तोत्राणि सन्ति। तथैव विवेकानन्दवर्याः अपि सामान्यजनाः वेदान्तं जानीयुः इति प्राक्टिकल् वेदान्त इति तेषां ग्रन्थाः सन्ति। एकवारं सर्वेपि पठन्तु। यतः विद्वद्गोष्ठीषु शास्त्रचिन्तनं कर्तुं शक्नुमः, प्रश्नानाम् उत्तरं दातुं शक्नुमः, किन्तु सामान्यजनाः यथा पृच्छन्ति तदा उत्तरं दातुं महान् क्लेशः भवति। इदानीं वेदान्तः अस्ति, वेदान्तस्य प्रचारः करणीयः इति एकवारम् अत्रैव उपन्यासकार्यक्रमः आसीत् सामान्यजनान् उद्दिश्य, गुरूणाम् आदेशः। अहमपि भाषणम् अकरवम्। तदा किं भवति, किं वक्तुं शक्यते? अध्यासपदं प्रयुञ्जामः न, अथवा साधनचतुष्टयमिति वदामो वा? कोऽपि नावगच्छति। अत्रैव संस्कृतज्ञानां क्लेशः वर्तते। शास्त्रीयशैल्या वक्तुं पारयामः, सामान्यशैल्या यथा सर्वेपि जनाः अवगच्छेयुः तथा वक्तुं शक्तिः सर्वेषां न भवति। अहं प्रत्यहम् अनुभवामि, तादृशान् प्रश्नान् ते पृच्छन्ति। तदा विभिन्नैः उदाहरणैः अवबोधः करणीयः एव। तदेव प्राक्टिकल् वेदान्तः इति। एवं शङ्करमार्गमेव अनुसृत्य सर्वत्र अठनं तैः कृतं, धर्मप्रसारः कृतः। तदनन्तरं प्राक्टिकल् वेदान्त। तैः अनुसरणं कृतं वा न वा इति न जानीमः, किन्तु वयं यदि पश्यामः तत्र अनुसरणं दृश्यते। यद्यपि शङ्करपरम्परा भिन्ना वर्तते अथवा विवेकानन्दवर्याणां वेदान्तपरम्परा भिन्नता वर्तते अत्र, तथापि अनुसरणं तु अवलोक्यते अत्र। तदनन्तरम् एकं वाक्यमति प्रायशः भवन्तः अपि श्रुतवन्तः इति चिन्तयामि। सहस्रं तत्त्वज्ञानिनः एकेन विवेकानन्दवर्येण समानाः इति। सहस्रं विवेकानन्दवर्याः एकेन भगवत्पादशङ्करेण समानाः इति वाक्यमस्ति। एतदनुसरणं दृष्ट्वा एव प्रायशः तद्वाक्यं कृतमिति मन्ये। अतः यदा वयं विवेकानन्दवर्यान् स्मरामः तदा सर्वदापि वेदान्तः कथं प्रापणीयः इत्येवम् अस्माभिः चिन्तनीयम्। तदनन्तरं द्वितीयः विचारः, अत्र युवानः सन्ति, सर्वदा तेषां लक्ष्यीभूताः के? युवानः एव। किमर्थम्? अत्रैव पश्यन्तु, अत्र तु युवानः सन्ति, अत्र उपविष्टवन्तः इत्यत्र कारणं प्रायशः अध्यापकानां सूचना इति मन्ये। यदि सूचना नास्ति चेत् यः कोऽपि छात्रः न याति, अहं जानामि।
पूर्वं तिरुपतौ तथैव यदि कार्यक्रमः शिक्षाशास्त्रस्य छात्राः अवश्यं भागं वहेयुः 100 छात्राः भवन्ति। अस्तु, वेदान्तस्य गोष्ठी अस्ति, वेदान्तप्रचारः अस्ति चेत् के आयन्ति? केवलं वृद्धाः आयान्ति। वृद्धाः अवगच्छन्ति, कर्तुं देहशक्तिः न भवति। अत एव विवेकानन्दः अचिन्तयन्, कान् प्रति अहं वदामि? युवानः यदि अवगच्छन्ति तर्हि एव देशः परिवर्तते। वस्तुतः चिन्मयानन्दस्वामिनाम् आङ्ग्लवचनं वर्तते, भवन्तः जानन्ति इति मन्ये। Actually, youth are not useless, they are used less. Youth are not careless, they are cared less. किन्तु वाक्यद्वयम् इदं विवेकानन्दवर्याणाम् इति बहवः वदन्ति। सत्यं। पश्यन्तु, एकवारं ते कठोपनिषदः एव उदाहरणानि ददति स्म सर्वदापि। नचिकेतसः कथा वर्तते खलु। नचिकेताः स्वर्गं गत्वा तत्र यमालयं गत्वा यमेन सह सम्भाषणम् अकरोत् इति वयं जानीमः। तदा यमः आशां प्रदर्शितवान्, यदिच्छति तद्ददामि। लोके जनाः यद्वाञ्छन्ति, वयं किं वाञ्छामः? सर्वदा देवालयं गत्वा श्रद्धां, मेधां, यशः, प्रज्ञां, यं कमपि अंशं न त्यजामः। विद्यां, बुद्धिं, श्रियं, बलं पश्यन्तु। किन्तु नचिकेताः तिरस्कृतवान्, केवलं ब्रह्मज्ञानम् अपेक्षितम् इति। तदनन्तरं ब्रह्मज्ञानं दत्तं, पश्चात् किमभूत्? सः पुनरागत्य राज्यभारं निरवहतु, अयमंशः प्रधानः। इत्युक्ते युवा भूत्वा, अधिकारी भूत्वा सः ब्रह्मणि मनः कृत्वा राज्यभारं कृतवान्। तादृशाः युवानः अपेक्षिताः, तदा भ्रष्टाचारः समूलं विनश्यति इति विवेकानन्दवर्याणामाशयः। तथैव ध्रुवः। यदि मधुसूदनसरस्वतीमहाभागानां व्याख्यानं पश्यामः, आर्थो जिज्ञासुरर्थार्थी ज्ञानी च भरशर्षभ, तत्र अर्थार्थी इत्यस्य उदाहरणं ध्रुवः, नचिकेताः इति ते अलिखन्। किमर्थं? सोऽपि पुनरागत्य राज्यभारं निरवहत्। एवं युवानः कुत्र तेषां मनः स्थापयेयुः? ब्रह्मणि अथवा यत्किञ्चित् उत्तमे वस्तुनि यस्मिन् कस्मिंश्चित् ते मनः स्थापयेयुः। तदा एव देशस्य उद्धारः इति केवलं यूनः एव लक्ष्यीकृत्य विवेकानन्दवर्याः कार्यमकुर्वन्। अधुनापि तथैव। कुत्र भवति? अत्रैव सन्ति। भवतां मनः कुत्र? यदा कार्यक्रमः समाप्यते, कदा अहं चलदूरवाणीम् उद्घाटयामि। पूर्वमेव निश्चयः भवति, अद्य एतत् चलनचित्रमस्ति अथवा रील्स् वर्तते। चञ्चलं मनः, तस्य नियन्त्रणं कथम् इति। नियन्त्रणार्थं यस्मिन् कस्मिन् वा उत्तमे वस्तुनि मनः निधाय कार्यं करणीयं। तस्य नीतिद्वयम् इति उच्यते विवेकानन्दवर्याणाम्। इच्छा स्वीकरणनीतिः, इच्छा परित्यागनीतिः इति। इच्छा स्वीकरणनीतिः इति कथं? यदि अपेक्षते स्वीकर्तुं पारयेयुः, यदा इच्छन्ति तदा त्यक्तुमपि भवतां शक्तिः भवेत्। तथा शक्तिरस्ति वा भवतां? भवन्तः एव चिन्तयन्तु। इदानीमत्रैव चलदूरवाणी वर्तते। चलदूरवाणीं त्यक्त्वा अहं सप्ताहपर्यन्तं स्थातुं शक्नोमि इति कोऽपि न वदति। घण्टापर्यन्तमपि स्थातुं न शक्यते। इच्छा स्वीकरणनीतिरस्ति, इच्छा परित्यागनीतिः अस्माकं नास्ति। अतः भवन्तः युवानः सन्ति अत्र, अग्रे यदा जीवन्ति तदा जीवनपद्धतिः कथं भवेत्?
कुत्रापि सम्पूर्णसंलग्नता न भवेत्। अडिक्षन् इत्युच्यते खल। अपेक्षा अस्ति चेत् अहम् उपयुञ्जे, अपेक्षा नास्ति वा त्यक्तुमपि अहं शक्तः। इदानीम् अभयम् इत्यस्य को अर्थः? फियर्लेस्नेस्। इफ् द पर्सन् इस् एबल् टु लिव् वितौट् अटाच्मेण्ट्, दट् इस् काल्ड् फियर्लेस्नेस्। रागेन विना यः कोऽपि जीवितुं शक्नोति चेत् अभयः इत्यर्थः। तस्य अभयगुणः वर्तते इति। किन्तु अस्माकं का गतिः अधुना? बहुत्र वयं पश्यामः आत्महत्या। अधुनापि परीक्षा वर्तते, परीक्षासमनन्तरं दुर्घटनाः भवन्ति। तर्हि यूनां मनस्थितिः कथम्? अपेक्षितं चेत् अपेक्षितमेव। सर्वदा कलहं कुर्वन्ति ज्येष्ठैः सह। द्विचक्रिका अपेक्षिता, यदि द्विचक्रिका न दाप्यते तर्हि अहं शालां न गच्छामि। तत्क्षणे एव आत्महत्या। क्षुल्लककारणानि निमित्तीकृत्य आत्महत्यादिकं वयं पश्यामः। अतः विवेकानन्दस्य स्मरणम् अस्माभिः सर्वदा करणीयं भवति। एवम् अन्यः विचारः, विवेकानन्दवर्याः प्रसिद्धाः अभवन् कथं जानन्ति वा? मेधाशक्त्या वा अथवा आत्मज्ञानेन वा? केन अंशेन प्रसिद्धाः? आङ्ग्लभाषाज्ञानेन। अन्यथा तस्य प्रस्तुतिरेव नासीत्। अधुना आङ्ग्लभाषाज्ञानमस्ति इति धिया एव केत्री नरेशः उक्तवान्, भवान् गच्छतु समुद्रोल्लङ्घनं कृत्वा चिकागो मध्ये भाषताम् इति। किमर्थं केत्री नरेशेन उक्तम्? आङ्ग्लभाषाज्ञानम्। अतः अहं सर्वान् निवेदयामि, अत्र संस्कृतं जानन्तु, संस्कृते स्खलनं न भवेत्, निरर्गलं भाषितुं शक्तिः भवेत् भवतां, तेन सह निरर्गलम् आङ्ग्लभाषा अपि भवेत्। If you learn communicative English knowledge, that is not enough. You should be in a position to convince the people. तदर्थमेव अहं योगशालां प्रविष्टवान्। विदेशीयपाठनस्य अवकाशः यदा आगतः अङ्गीकृतवान्। अधुना सन्तोषम् अनुभवामि। प्रत्यहमपि कक्षा भवति, आङ्ग्लभाषया एव वदामि। सर्वे मां पृच्छति, कथं भवान् अनुवादं करोति? महान् क्लेशः भवति। संस्कृतवाक्यानाम् अनुवादः आङ्ग्लभाषा इत्युक्ते कथं शक्यते? अध्यासः इति भवति। अतस्मिन् तद्बुद्धिरध्यासः। अनुवादं कर्तुं न शक्नुमः। तथैव तेपि अवगन्तुं न पारयन्ति। तदर्थं भवन्तः अत्र सन्ति, प्रायशः सर्वेपि संस्कृतं जानन्ति इति मन्ये, संस्कृते व्यवहर्तुमपि जानन्ति। संस्कृतभाषायां कौशलं भवेत्, भाषणकौशल्यं, लेखनकौशलादिकं। तेन सह आङ्ग्लभाषायामपि निपुणता भवद्भिः प्रापणीया। तदा एव विवेकानन्दस्मरणदिनस्य उपयोगः भवति। अन्यथा अन्यः एकः जन्मदिनोत्सवः आयाति, अन्यः कश्चन अभ्यागतः एवमेव आगच्छति, सः भाषते, एवमेव कार्यक्रमः अनुवर्तते, उपयोगः कोऽपि न भवति। मम विद्यालयेपि अहं कथयामि, यदि जन्मदिनोत्सवः आचर्यते तदा अस्माभिः किं चिन्तनीयं? केवलं स्मरणं न, तस्य महात्मनः यम् अंशम् अहम् अन्वेतुं शक्नोमि। अधुनापि तथैव विवेकानन्दस्य सागरनिबाहगुणाः सन्ति, जानामि अहं। तेषु गुणेषु कं गुणम् अहम् अन्वेतुं शक्नोमि इति चिन्तनं कृतवन्तो वा? तथा चिन्तनं करणीयं। तदा एव
यस्मिन् कस्मिन् वा पदे तिष्ठन्तु यथा रत्नं समागच्छतु काञ्चनेन इति उच्यते अथवा नरत्नमन्विष्यति मृग्यते हि तत् इति वचनमस्ति तद्वत् अवकाशाः आयान्ति। मम जीवनमेव तत्र उदाहरणम्। अहं चिन्तयामि आङ्ग्लभाषा अध्येतव्या तथैव संस्कृतभाषा न विस्मरणीया इति। इदानीं पश्यन्तु अहं निरर्गणम् अत्र भाषे, वस्तुतः अहं कुत्रापि संस्कृतभाषणं न करोमि। संस्कृतभाषणस्य अवकाशः अपि मया कदापि न प्राप्यते। अत्र तु सर्वदा प्रचलति, भवतां विशेषः न। तथापि अधुना मम जिह्वायां संस्कृतं नृत्यति इत्यत्र कारणं संस्कृतभाषाविषये प्रीतिः तथैव महात्मनां जीवनं दृष्ट्वा अन्वयस्य प्रयत्नः। अतः पुनः वदामि, भवन्तः युवानः सन्ति, विवेकानन्दवर्याणाम् अनुवादान् पठन्तु। निर्वाणषट्कस्य अनुवादः वर्तते आङ्ग्लभाषायां, वैराग्यशतकस्य अनुवादः वर्तते। तदनन्तरम् अन्तर्जाले गच्छन्ति चेत् सम्पूर्णतया विवेकानन्दसम्पुटम् इति लभ्यते। तथैव विवेकस्मृतिः इति ग्रन्थः वर्तते, प्रायशः जानन्ति इति मन्ये। यथा पराशरस्मृतिः, याज्ञवल्क्यस्मृतिः, मनुस्मृतिः, तद्वत् आधुनिककाले विवेकस्मृतिः इति संस्कृतभाषायाः श्लोकाः एव सन्ति। एकवारं पठन्तु। यतः कदाचित् पूर्वकालिकविचाराः अत्र अन्वेतुं न शक्याश्चेत् विवेकानन्दस्य तत्त्वानि अन्वेतुं वयं नूनं शक्नुमः। अतः तथा कुर्वन्ति इति विश्वसिमि। प्रायशः समयः अतीतः इति मन्ये। विषयः निरपेक्षः, समयस्तु सापेक्षः। अतः अस्माकं कश्चन दोषः, यदि भाषणम् आरभामहे न अन्तयामः, किन्तु समयपालनमपि विवेकानन्दवर्याणां कश्चन गुणः इति विचिन्त्य अत्र भाषणार्थम् अवकाशं दत्तवद्भ्यः समेभ्यः धन्यवादान् समर्पयामि। यतः शृङ्गेरी एव मम जन्मभूमिः। अत्रैव हेग्गद्दे इति ग्रामः वर्तते, तत्रैव लब्धजनिः। पूर्वमपि अत्र आगतवान् अहं। मुरलीधरशर्माणः अपि आगच्छन्तः आसन् प्रौढशालां प्रति। तत्समये प्रायशः मठस्य समीपे आसीत् इति मन्ये अयं परिसरः। अत्र भवनमेव नासीत्। तदा प्रवेष्टुम् इष्टवान्, किन्तु केनचित् कारणेन अशक्तः अभवम्। अतः मैसूरुनगरं गत्वा पठितवान्। तत्पश्चात् तिरुपतिं गत्वा तेषामेव मुरलीधरशर्मणां सविधे एव कार्यमपि अकरवम्। अतः आगमने एव एते अपृच्छन् चन्द्रकान्तवर्याः, पूर्वं भवता अत्र आगतं वा इति। तदा ममापि आश्चर्यम् अभूत्। किमर्थमित्युक्ते अत्रैव लब्धजनिः, सर्वदा अत्र आगच्छामि, एतेनैव मार्गेण गच्छन् अभूवम्। तथापि प्रायशः 2 वा 3 वा अत्र आगतवान्। गणेशपण्डितवर्याः यदा आसीत् तदा अहम् आगतवान्। अतः अनेन व्याजेन आगन्तुं शक्तः अभवम्। तत्र कारणीभूताः चन्द्रकान्तवर्याः इति नारायणवद्यः अभणत्। यतः ते एव मम नाम सूचितवन्तः इति। न जाने मयि किं सामर्थ्यमस्ति, का प्रतिभा वर्तते इति। तथापि प्रदत्ते समये विवेकानन्दविषये मम चिन्तनं यदस्ति तस्य प्रस्तुतिम् अहम् अकार्षम्। अत्र उक्ता अनुक्ता द्विरुक्ता दुरुक्तानां समीकरणं तु विद्वदनीनम् इत्युक्त्वा इदं भाषणं मम आराध्यदेवस्य पादारविन्दयोः समर्प्य विरमामि। सर्वेभ्यः नमांसि। यदा विदेशे विवेकानन्दवर्याणां भाषणं श्रुत्वा सर्वे मूकविस्मिताः
तद्वत् अत्रापि वयं सर्वे छात्राश्च विस्मिताः। आत्मोद्धारः लोकोद्धारश्च कथं कृतं स्वामिवर्यैः स्वामिपादैः, भगवत्पादानां शङ्कराचार्याणां जीवनम् अत्र कथं लक्ष्यते एतेषां जीवने इति छात्रैः अस्माभिः किं करणीयम् इति अस्मान् सर्वान् उद्बोधितवन्तः आचार्याः सुधीरवर्याः। तेभ्यः विद्यापीठपक्षतः सान्दर्भिकं धन्यवादं समर्पयामि। परिसरनिदेशकान् सम्प्रार्थये आचार्याणां सुधीरवर्याणां सम्माननं कुर्वन्तु इति। इदानीं सम्माननकार्यक्रमः राङ्कवादिप्रदादेन सम्माननं कुर्वन्ति अस्माकम् आचार्याः हंसधरझावर्याः। धन्यवादाः निदेशकवर्येभ्यः। इदानीं सभाध्यक्षान् सम्प्रार्थये स्वीय आध्यक्षभणित्या अस्मान् उद्बोधयन्तु इति। यं सैवा समुपासते शिवेते ब्रह्मेति वेदान्तिनो बौद्धा बोधेते प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैन शासनरता कर्मेति मीमांसका सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः। शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय। सम्मान्याः अद्यतन कार्यक्रमस्य मुख्यातिथ्यः आचार्याः विद्वान् एच.एम. सुधीरवर्याः मञ्चे विराजमानाः। अस्मदीयाः सम्मान्याः सहनिदेशकमहोदयाः आचार्य चन्द्रकान्तवर्याः, सञ्चालकाः डॉक्टर नारायण वैद्यमहाभागाः, सभायां विराजमानाः अस्माकं विद्वांसः आचार्याः हरिप्रसाद महोदयाः, अन्येपि विद्वद्बान्धवाः तथा च अस्माकं प्रेयांसः छात्राः छात्र्यश्च। वस्तुतः कार्यक्रमोऽयम् अत्यन्तं महत्वपूर्णः। अस्मिन् विषये बहु किमपि इदानीं भवद्भिः श्रुतम्। अस्माकं मुख्यातिथिभिः कार्यक्रमस्य विषये, कार्यक्रमप्रमुखस्य विषये बहु किमपि उक्तम् उद्बोधितं। सर्वमपि उद्बोधनं तेषां ज्ञानप्रदम्
इति स्पष्टम् अनुभूतम् अस्माभिः। अस्माकं छात्राणां कृते नूनमेव लाभप्रदमस्ति। एतदर्थं तेषां हृदयेन कार्तज्ञं बिभार्मि परिसरपक्षतः। अस्तु, बहु किमपि इदानीम् अवशिष्टं नास्ति वक्तव्यं, यतः कालः अधिकः जातः अस्ति। कैश्चिदेव वाक्यैः उपसंहरामि। कार्यक्रमोऽयं विवेकानन्दजयन्त्युत्सवम् अधिकृत्य विद्यते। भवन्तः ज्ञातवन्तः एव, जानन्ति एव। तत्र राष्ट्रीययुवदिवसकार्यक्रमाङ्गतया अस्माकं छात्राणां प्रदर्शनमपि भाषणमपि जातं। तत्र अस्माकं छात्राः पुरस्कृताः अपि जाताः। अतः सर्वेपि ये खलु पुरस्कृताः, ये इदानीम् अनन्तरं पुरस्कृताः भविष्यन्ति इति धिया सर्वेपि अस्माकं छात्राः अपि अभिनन्दनीयाः, आशीर्वाद्याः सन्ति। विवेकानंद महोदय विषये, स्वामी विवेकानंद महोदय विषये तो बहु किमपि इदानीं भवद्भिः श्रुतमेव। केवलं तेषां यच्चरित्रमपि समग्रतया अस्माभिः अनुसरणीयमस्ति। तेषां चरित्रं, तेषां राष्ट्रप्रेम, तेषां भारतीयानां प्रति स्नेहः, भारतीय संस्कृतिं प्रति स्नेहः सर्वमपि अविस्मरणीयमस्ति, आचरणीयमस्ति इति वयं सर्वे जानीमहे। एतदेव अस्य कार्यक्रमस्य अद्यतन उत्सवस्य लक्ष्यं अस्माभिः मनसि अवधार्यं, यत् तेषां समग्रमपि चरित्रम् अस्माकं कृते अनुपालनीयमस्ति। यथा देशस्य कृते जानन्ति एव, इदानीम् उक्तवन्तः अपि अस्माकम् अतिथयः, यत् विदेशे अपि, अमेरिकादेशे अपि गत्वा कथं भारतीय संस्कृतिध्वजम् उत्तोलयामास इति भवन्तः सर्वेपि जानन्ति। तथैव अस्माकं छात्रैः अपि, युव विद्यार्थिभिः सर्वैरपि तथैव भाव्यं देशस्य कृते कथं किं वा कर्तुं शक्यते। अधिकं न वच्मि। अत्र कार्यक्रमे ये सहायकाः सन्ति, अस्माकं सह निदेशक प्रभृतयः विद्वांसः, अन्येपि विद्वन्मित्राणि, ते सर्वेपि अभिनन्दनीयाः सन्ति। इदानीं साहाय्यं कुर्वन्त्यः अस्माकं छात्र्यः अपि सन्ति, सर्वदैव कुर्वन्ति। एताः अपि आशीर्वाद्याः अभिनन्दनीयाः सन्ति। भवन्तः सर्वेपि अद्य अस्मिन् कार्यक्रमे अभिनन्द्यन्ते इत्येव कथित्वा अधिकं नोक्त्वा विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतम्। आचार्येभ्यः सान्दर्भिकं धन्यवादान् समर्पयामि। धन्यवादाविष्कृतिः। आचार्याणां स्वामी विवेकानन्दवर्याणां जयन्त्युत्सवः अत्र साप्ताहिकरूपेण आचरणीयः इति कुलपतिभिः वयम् आदिष्टाः। तथैव अत्र निदेशकानां प्रेरणया अस्माभिः अयं
कार्यक्रमः आयोजितः। अयं कार्यक्रमः अत्र सुसम्पन्नः। वयं एक दो वाक्य बच्चों के लिए। कुलपति जी ने स्वयं कहा था जो हमारे बच्चों का जहाँ तक हो सके इसमें योगदान होना चाहिए, ये युव निधि कोष है, उनकी शब्दावली थी। ये कम से कम हमारे बच्चे 11 रुपये तो दे ही सकते हैं, बहुत खर्च कर देते हैं इधर उधर में। तो इस भावना से जिन्होंने दिया, जो नहीं दे पाए हैं वो दे सकते हैं। नहीं 11 है, कम भी देंगे वो भी चलेगा, क्योंकि यहाँ कोई सीमा तो है ही नहीं। तो वो उनकी भावना को आप तक पहुँचा दिया हूँ। ये बड़े स्नेह से कह रहे थे कि हमारे बच्चे कम से कम सभी यदि 11 रुपया दे देंगे तो बहुत कुछ हो जाएगा। तो इस भाव को आदर करते हुए जो संभव हो सबके सब, यहाँ अभी नहीं है तो बाद में भी गुरुजी के पास आप दे सकते हैं। तो यही, और अधिक कहना क्या है, बहुत बच्चे तो दे ही दिए हैं। सबको धन्यवाद और आशीर्वाद। अस्माकं सम्पोषकाः, कुलपतिवर्याः, कुलसचिववर्याश्च तेभ्यः हार्दं कार्तज्ञं विनिवेदयामि। अत्र अयं कार्यक्रमः अनुष्ठेयः इति अस्मासु कार्यक्रमस्य भारं स्थापितवन्तः। तेषां मार्गदर्शनेन वयम् अत्र कार्यक्रमपि आयोजितवन्तः, सर्वं सम्पन्नीकृतवन्तः। तेभ्यः आचार्येभ्यः, हंसदरजावर्येभ्यः, अस्माकं निदेशकवर्येभ्यः कार्तज्ञं विनिवेदयामि। एवमेव सुदूरात् समागत्य स्वामी विवेकानन्दवर्याणां विचारमत्र, तेषां जीवनशैली कथमासीत्, कथं ते विदेशे स्वदेशे च धर्मस्य प्रतिष्ठापनं कृतवन्तः, वेदान्तविचाराणां कथं प्रसारं कृतवन्तः, आत्मोद्धारः सर्वैः करणीयः, उद्धरेदात्मनात्मानं नात्मानमवसादयेत्, आत्मैव ह्यात्मनो बन्धुः, आत्मैव रिपुरात्मनः इति सन्देशम् अत्र प्रस्तुतवन्तः। अस्माकम् उद्बोधनमपि दत्तवन्तः आचार्याः सुधीरवर्याः। तेभ्यः अपि हार्दं कार्तज्ञं विनिवेदयामि। अस्माकं सहनिदेशकवर्याः प्रास्ताविकभाषणं कृत्वा स्वामी विवेकानन्दवर्याणां जीवनमपि अत्र प्रस्तुत्य अस्मान् उद्बोधितवन्तः चन्द्रकान्तवर्याः आचार्याः। तेभ्यः अपि कार्तज्ञं विनिवेदयामि। अस्माकं मित्राणि गुरुसदृशाः सर्वेपि अत्र प्राध्यापकाः समवेताः सन्ति। तेभ्यः अपि कार्तज्ञं विनिवेदयामि। अस्माकं जयन्त्युत्सवसमितेः मुख्याः नारायणवैद्यवर्याः अपि बहुविधकार्यं कृत्वा कार्यक्रमस्य सफलतायै स्वीय सम्पूर्णं प्रयत्नं दत्तवन्तः। तेभ्यः अपि कार्तज्ञं विनिवेदयामि। अस्माकं छात्राः अधिकतया अत्र शिक्षाशास्त्रछात्राः एव दृश्यन्ते। सर्वेपि अत्र सम्मील्य कार्यक्रमस्य सफलतायै कारणीभूताः अभूवन्। तेभ्यः अपि छात्रेभ्यः कार्तज्ञं विनिवेदयामि। अस्माकं कार्यालयीयाः गुरुराजभट्टादयः अस्य कार्यक्रमस्य सफलतायै बहु साहाय्यं कृतवन्तः। तेभ्यः एवं रवीशवर्येभ्यः अन्येभ्यः सर्वेभ्यः अपि कार्तज्ञं विनिवेदयामि। धन्यवादाः। कार्यक्रमोऽयं राष्ट्रगानेन समाप्यते। वयं सर्वे उत्थाय राष्ट्रगानं कुर्मः। जनगणमन अधिनायक जय हे रतभाग्यविधाता, पंजाब सिंधु गुजरात मराठा द्राविड उत्कल वंगा, विंध्य हिमाचल यमुना गंगा उच्छल जलधि तरंगा। तव शुभ नामे जागे, तव शुभ आशीष माहे,
गाहे तव जय गाथा। जनगणमङ्गलदायक जय हे भारत भाग्य विधाता। जय हे जय हे जय हे जय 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 हे। भारत माता की जय।